भगवद्भक्तस्मरणम्। प्रह्लादनारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक भीष्मदाल्भ्याम् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादि पुण्यानिमान् परमभागवतान् स्मरामि। बलिर्विभीषणो भीष्मः प्रह्लादो नारदो ध्रुवः षडैते वैष्णवाः प्रोक्ता स्मरणं पापनाशनम्। धर्मो विवर्धति युधिष्ठिरकीर्तनेन पापं प्रणश्यति वृकोदरकीर्तनेन। शत्रुर्विनश्यति धनञ्जयकीर्तनेन माद्रीसुतौ कथयतां न भवन्ति रोगाः। सोमनाथं वैद्यनाथं धन्वन्तरिमथाश्विनौ एतान् संस्मरतः प्रातः व्याधिस्पर्श न विद्यते। कपिलं कामधेनुं च कल्पवृक्षमणिं तथा समुद्रसहितां लक्ष्मीं कुबेरं च शशि स्मरेत्। नारायणेति वाग्वल्वी चतुरक्षरपल्लव धर्मार्थकाममोक्षाश्च परदानार्थसंशयाः।